अद्य नवदिल्ल्याम् आयोज्यमानस्य आरक्षि महानिदेशकानां महानिरीक्षकाणां च त्रिदिवसीयस्य अखिल भारतीय सम्मेलनस्य समापनं भविष्यति। सम्मेलने अध्यन्तार्जाल अपराधस्य, मादक द्रव्योपयोग विरोधस्य, आतंकवाद रोधस्य च विषये विशेषतः चर्चा। प्रधानमन्त्री अपि अद्य एतस्मिन् सम्मेलने स्यात् उपस्थितः। प्रधानमंत्री नरेंद्र मोदी सोमवासरे केन्द्रशासित प्रदेशस्य अंडमान निकोबार द्वीप समूहस्य 21 बृहत्तमानां साम्प्रतं यावत् नामरहितानां द्वीपानां नामकरण समारोहे भागं गृह्णीयात्। प्रधानमंत्री सुभाष चंद्र बसु नेतृवर्याय समर्पितस्य राष्ट्रिय स्मारकस्य अपि अनावरणं करिष्यति। ऋतुविज्ञानवेत्री सोमा सेन रॉयः उक्तवती यत् आगामिषु 5 दिवसेषु तापमाने न्यूनता भविष्यति। एतस्मात् जनवरी मासस्य 24 दिनाङ्के उत्तराखण्ड, जम्मू कश्मीर, हिमाचल प्रदेशेषु अतिवृष्टेः संभावना अस्ति। दिल्लीं निकषा 24 दिनाङ्कस्य रात्रेः आरभ्य 25 दिनाङ्कं यावत् अल्पवृष्टेः संभावना अस्ति। ब्राजील देशस्य राष्ट्रपतिः लूला डा सिल्वा सेनाप्रमुखम् अरुडा इत्येतं पदात् बहिष्कृतवान्। सेनाप्रमुखे अरुडा इत्येतस्मिन् विरोधान् आन्दोलकानां विरुद्धे कार्यजाते विफलतायाः आसीत् आरोपः। ओडिशा राज्ये प्रवर्तमानायां हॉकी विश्वचषक प्रतियोगितायां विशेषस्पर्धायाम् अद्य भारतीयं दलं न्यूजीलैण्ड दलं विरुद्धं स्पर्धेत। प्रागुपान्त्यचक्रे प्रवेशार्थम् एतस्यां स्पर्धायां भारतस्य जयः अनिवार्यतां भजते। अभिवादे, अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् जीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। नवदिल्ल्याम् आयोज्यमानस्य आरक्षि महानिदेशकानां महानिरीक्षकाणां च अखिल भारतीय सम्मेलनस्य अद्य समापनं भविष्यति। प्रधानमन्त्री नरेंद्र मोदी अद्य अपि सम्मेलने भागग्रहणं करिष्यति। त्रिदिवसीयम् एतत् सम्मेलनं शुक्रवासरे आरब्धम्। सम्मेलने सर्वेषां राज्यानां केन्द्रशासित प्रदेशानाम् आरक्षिबलानां महानिदेशकाः, महानिरीक्षकाः, केन्द्रीय आरक्षिबलानाम् अन्य सुरक्षा गुप्तचराभिकरणानां च वरिष्ठाधिकारिणः अपि भागग्रहणं करिष्यन्ति। प्रधानमन्त्री नरेंद्र मोदी सोमवासरे केन्द्रशासित प्रदेशस्य अंडमान निकोबार द्वीप समूहस्य 21 बृहत्तमानां साम्प्रतं यावत् नामरहितानां द्वीपानां नामकरण समारोहे भागं गृह्णीयात्। स्वातन्त्र्यस्य अमृतकाले परमवीरचक्रेण सम्मानितान् वीरसैनिकान् प्रति श्रद्धाञ्जलिरूपेण एतेषां द्वीपानां नामकरणं परमवीरचक्रविजेतॄणां नामधेयेन कृतमस्ति। प्रधानमन्त्री कार्यालयेन शनिवासरे विज्ञापितं यत् पराक्रमदिवसस्य अवसरे प्रधानमन्त्री नरेंद्र मोदी अंडमान निकोबार द्वीपगते नामकरणसमारोहे 11 वादने दृश्यश्रव्यतन्त्रीय समुपवेशनद्वारा भागं गृह्णीयात्। कार्यक्रमावधौ प्रधानमन्त्री नेतृवर्य सुभाष चंद्र बसु द्वीपे निर्मितस्य नेतृवर्याय समर्पितस्य राष्ट्रीय स्मारकस्य आदर्शस्वरूपस्य अपि अनावरणं करिष्यति। ऋतुविज्ञानवेत्री सोमा सेन रॉयः उक्तवती यत् आगामिषु 5 दिवसेषु तापमाने न्यूनता भविष्यति। एतस्मात् जनवरी मासस्य 24 दिनाङ्के उत्तराखण्ड, जम्मू कश्मीर, हिमाचल प्रदेशेषु अतिवृष्टेः संभावना अस्ति। दिल्लीं निकषा च 24 दिनाङ्कस्य रात्रेः आरभ्य 25 दिनाङ्कं यावत् अल्पवृष्टेः संभावना अस्ति। प्रधानमन्त्रिणः नरेंद्र मोदिनः विषये BBC इत्येतया वाहिन्या निर्मितस्य विवादास्पद वृत्तचित्रस्य विरोधः निरन्तरं जायते। एतस्मिन् विषये देशस्य सेवानिवृत्ताः न्यायाधीशाः, सेवानिवृत्ताः प्राशासनिकाधिकारिणः, पूर्वसैन्यपदाधिकारिणः च पत्राणि लिखितवन्तः। तत्र पत्रे उल्लिखितं यत् BBC इत्येषा वाहिनी इंडिया द मोदी क्वेश्चन
इत्याख्यं वृत्तचित्रं ब्रिटेन देशीय साम्राज्यगतायाः वञ्चनायाः पुनः उद्भवस्य प्रमाणमात्रम् अथ एतद् वृत्तद्वारा BBC इत्येतस्याः वाहिन्याः भारतं प्रति पूर्वाग्रहः नकारात्मकचिन्तनं च सहजतया दृश्यते। ध्यातव्यमस्ति यत् आहत्य एतस्मिन् पत्रे 2,300 जनानां हस्ताक्षराणि सन्ति। एतस्य हि पत्रस्य समन्वयकौ रॉ इत्यस्य पूर्वप्रमुखः सञ्जीव त्रिपाठी अथ पूर्वराजदूतः बी मुखर्जी इत्येतौ स्तः। तावदत्र पत्रे BBC द्वारा प्रसार्यमाणायाः वृत्तचित्र श्रृङ्खलायाः विषये लिखितमस्ति यत् समग्रमपि वृत्तचित्रं न केवलं भ्रामकम् अपि तु स्पष्टतः एव एकपक्षात्मकं प्रतिवेदनस्वरूपमिति, यत्र भारतीय उच्चतमन्यायालयस्य निर्णयस्य अवहेलनां विधाय किं वा भारतस्य 75 वर्षात्मिकीं स्वतन्त्रतां लोकतन्त्रात्मकतां च उद्दिश्य अनेके अनर्गलप्रश्नाः उत्थापिताः सन्ति। प्रधानमन्त्रिणं नरेन्द्रमोदिनम् आश्रित्य BBC द्वारा निर्मितस्य वृत्तचित्रस्य उपस्थापकानि यूट्यूब इत्येतस्य अनेकानि सङ्केतानि अवरुद्धानि सन्ति। सूत्रानुसारम् एतस्य वृत्तचित्रस्य विवादास्पदमङ्कं या यूट्यूब लेखा उपस्थापयति तावद् एतद्वृत्तचित्रसमुपस्थापकानि तल्लेखासम्बद्धानि सङ्केतकानि अपि अवरुद्धानि क्रियमाणानि सन्ति। एतेन सह यूट्यूब सङ्केतकयुक्तानि 50 अपि अधिकानां ट्वीट् सन्देशानाम् अवरोधनाय अपि निर्देशाः दत्ताः सन्ति। भारतीय ज्ञान परंपरायाः विशेष प्रसारणपरम् उद्देश्य निध्याय IIT खड़गपुर इत्यस्य प्रोफेसर जॉय सेन इत्येतेन अनतिचिरम् उपस्थापितमस्ति विशेष कालन्धर स्वरूपं, यद्द्वारा प्राचीन शास्त्र परंपरामाश्रित्य भारतस्य ज्ञान विज्ञान महिम्नः प्रस्तुतिः कृतास्ति। आयान्तु सविवरणं पश्यामः वार्ताहर सुनील जोशी कृतम् एतत् विशेष प्रतिवेदनम्। गौरवशालिन्याः भारतीय ज्ञान परंपरायाः उत्कर्षः सर्वविदितः एव, परञ्च पाश्चात्य प्रशासकैः वैज्ञानिकैः दार्शनिकैश्च सम्भूय भारत महिम्नः कृतः अनारतम् अपकर्षः। What is happening today, the old order science, the reductionist science, the Newtonian, Darwinian, the Marxist and the Freudian science is taking a backseat. Instead, there is a postmodern science, the non-linear science, the quantum science, the nanoscience, the green and the inclusive science, which is slowly recognizing the age-old wisdom of Indian knowledge system. अनेन हि कारणेन वैश्विकैः अनेकैः दर्शनविज्ञानाध्यात्मभावयुतैः प्रकृष्टपुरुषैः तेषां खण्डनं विहाय सततं भारतीया ज्ञान विज्ञान प्रज्ञान प्रणाली विश्वमंचे मंडिता। So this is the whole foundation of Indian knowledge systems, which is a complete foundation which says Urdhva Moolam, the roots above and the branches below, where the entire knowledge systems evolves from the material to the moral, ethical, cultural and the spiritual. So in Indian knowledge systems, all the levels, all the branches finally go back to the roots. निष्कर्ष रूपेण अस्याहि प्रमाणं 23-द्विसहस्रतम वर्षस्य एकस्मिन् कालान्धरे दरीदृश्यते। Calendar begins in the month of January with a discussion that happened in 1893 between Swami Vivekananda, electrician Nicholas Tesla, great physicist Hermann Helmholtz and great electrician Lord Kelvin, who was one of the proto-fathers of quantum physics. And they discussed about the relationship between the two denominators of prana and akasha and force and matter in modern science, which is the beginning of Indian knowledge systems. This is the month of May when Elia Prajajain in the 70s got his Nobel Prize, and he published a Nobel Prize winning book which has the picture of Natarajan as a symbol of quantum physics and cosmological balance and cosmology itself. And finally,
it was published in another bestseller, which is The Tao of Physics. And the year 2004, Nataraj was accepted by the top scientist in CERN in Switzerland. Last year, in 2022, the Nobel Prize in Physics, which is by Alan Aspect and his team, points out the whole foundation of the integrated, interconnected bed of consciousness that pervades the whole cosmos and also the consciousness within, which is the Akhanda Mandalakaram Vyaptam Yena Characharam, and the famous quotations from the Isha Upanishad and the Gita, which says Sarvabhutas Tatmanam and Sarvabhutani Chatmani. Everything is built within that one, and that one is also embedded in everything, and the two together forms the integrity in the whole universe. So it shows that Indian knowledge system today has entered the world stage, and you can see the top scientists and about 10 Nobel laureates talking about Indian knowledge systems again and again. विश्वगुरुः भारतवर्षम् इति शीर्षकयुतः अयं कालन्धरः अस्मिन् सम्पूर्णे अपि वर्षे जनजनेषु विश्वचेतनायै भौतिकप्रगत्यै आध्यात्मिकोन्नत्यै च भारतीयमनीषिणाम् अनुसन्धानं प्रख्यापयिष्यति इति निश्चप्रचम्। वार्तावल्यै सुनीलः जोशी, डीडी न्यूज़। ब्राजील देशस्य राष्ट्रपतिः लूला डा सिल्वा सेनाप्रमुखम् अरोड़ा इत्येतं पदात् बहिष्कृतवान्। सेनाप्रमुखे अरोड़ा इत्येतस्मिन् विरोध आन्दोलनकानां विरुद्धे कार्यजाते विफलतायाः आसीत् आरोपः। ओडिशा राज्ये प्रवर्तमानायां हॉकी विश्वचषक प्रतियोगितायां विशेषस्पर्धायाम् अद्य भारतीयं दलं न्यूजीलैण्ड दलविरुद्धं स्पर्धेत। प्रागुपान्त्यचक्रे प्रवेशार्थम् एतस्यां स्पर्धायां भारतस्य जयः अनिवार्यतां भजते। भारत न्यूजीलैण्ड दलयोः मध्ये क्रीडितायां द्वितीयैकदिवसीय स्पर्धायां भारतेन न्यूजीलैण्ड दलं 8 क्रीडकसुरक्षापूर्वकं पराजित्य त्रिस्पर्धायुतायाम् एकदिवसीय श्रृङ्खलायां स्पर्धाद्वयं विजित्य अजेयता अस्ति आसादिता। स्पर्धा पुरुषरूपेण मोहम्मद शमी इत्येषः चितः जातः। प्रिय दर्शकाः, सद्य एव भवन्तः द्रष्टुं शक्नुवन्ति वार्तावल्याः नूतनाङ्कस्य पुनः प्रसारणं। तावत् पश्यन्तु एतन् नूतनाङ्कगतं वैशिष्ट्यम् अस्मदीयेन प्रचारपरेण चलचित्रेण। कार्यवांश्चैव भिक्षुकः भाषायाः प्रयोगपरं संवर्धनं परिपोषयितुं सिद्धः वाराणस्याः वैदिकविज्ञानकेन्द्रस्य एषः संस्कृतसम्भाषणवर्गः। योग कर्मसु कौशलम। योग से कर्म में कौशल आता है और कर्म में कुशलता से ही योग की सिद्धि होती है। राम करे ऐसा हो जाए मेरी निंदिया तोहे मिल जाए मैं जागूं। वार्तावली इति कार्यक्रमस्य प्रसारणं प्रति शनिवासरं सायं 6:00 भविष्यति। पुनः प्रसारणं च प्रति रविवासरं प्रातः 7:30 भविष्यति। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।